अनिर्वाच्या विद्या द्वितय सचिवस्य प्रभवतो विवर्तायस्य इते विगतनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम् समन्वयाध्यायस्य प्रथमवर्णकम् अस्माभिः पठ्यमानमस्ति। तत्रापि पूर्वपक्षभागः समाप्तः अस्ति। पूर्वपक्षः कीदृशः आसीत् इत्युक्ते वेदान्तैः यदि भूतं ब्रह्म बोध्यते तर्हि भूतस्य वस्तुनः मानान्तरेणापि ग्रहीतुं शक्यत्वात् वेदान्तानाम् अनुवादकत्वलक्षणम् अप्रामाण्यं स्यात्। कोऽर्थः इत्युक्ते भूतं वस्तु मानान्तरेण ग्रहीतुं शक्यते, मानान्तरेण गृहीत्वा वक्तुं शक्यते। ब्रह्म यदि भूतं वस्तु तच्च यदि वेदान्तैः प्रतिपाद्यते तर्हि वेदान्तानाम् अपौरुषेयत्वं न स्यात्, यतो हि अर्थं ज्ञात्वा शब्दरचना इति न्यायेन वेदान्तानामपि ब्रह्मबोधकानां वेदान्तानामपि पुरुषेण रचना कर्तुं शक्येत। तथा च मानान्तरेण ब्रह्म गृहीतं तदेव वेदान्तवाक्येन बोधितं चेत् अनुवादकत्वं स्यात् इति पूर्वपक्षिणः आक्षेपः आसीत्। तर्हि वेदान्तानाम् अनुवादकत्वं मास्तु इत्येतदर्थं किं क्रियताम् इत्युक्ते एकम् उपायं सूचयति पूर्वपक्षी। कः सः उपायः इत्युक्ते भूतं ब्रह्म बोधयति चेत् खलु अनुवादकत्वं स्यात्। भूतं वस्तु मानान्तरेण ग्रहीतुं शक्यते इति कृत्वा अतः किं क्रियताम्? क्रियापरत्वं वेदान्तानां भवतु, कार्यपरत्वम् आतिष्ठामहे इति पूर्वपक्षिणा उक्तम्। कार्यं तु मानान्तरेण ग्रहीतुं न शक्यते, अपौरुषेयेण वेदान्तेन एव तद् बोधनीयम्। तर्हि कार्यपरत्वं वेदान्तानां यदि स्वीक्रियते तर्हि अशक्यरचनात्वेन अपौरुषेयत्वं भवति, अनुवादकत्वलक्षणम् अप्रामाण्यमपि न भवति, प्रामाण्यं संरक्षितुं शक्यते इति आशयेन पूर्वपक्षिणा उक्तमासीत् कार्यपरत्वं वेदान्तानां भवतु इति। तत्र सिद्धान्तिना अस्य मतस्य खण्डनं कथं कर्तव्यम् इत्युक्ते सिद्धं वस्तु मानान्तरेण प्राक् एव ज्ञातुं शक्यते, ज्ञात्वा वक्तुं शक्यते इति त्वया उक्तम्। अहं त्वां पृच्छामि, सिद्धं ज्ञातुं शक्यते कार्यं न ज्ञातुं शक्यते इति उक्तं किल। कीदृशं कार्यं न ज्ञातुं शक्यते? यदि कार्यं न ज्ञातुं शक्यते तर्हि अज्ञात्वा अनुष्ठातुं शक्यते वा? ज्ञात्वा खलु अनुष्ठेयं वर्तते। तदानीं पूर्वपक्षी स्वकीयम् अभिप्रायं वदति। कीदृशं कार्यम् अभिप्रेतम् इति खलु भवान् सिद्धान्ती मां पृच्छति। अपूर्वं कार्यम् इति प्राभाकरो वदति। अपूर्वं कार्यम्, इदम् अपूर्वं नाम किम् इत्युक्ते यागः इति काचित् क्षणिका क्रिया। सः यागः क्षणद्वयं तिष्ठति अनन्तरं नश्यति। तर्हि यागः स्वर्गस्य साधनम् इति खलु वेदेन बोध्यते। यागः क्षणद्वये नश्यति चेत् कथं सः स्वर्गसाधनं स्यात् इत्युक्ते मध्ये किञ्चित् अपूर्वं वर्तते। यागजन्यं स्वर्गजनकम् अपूर्वं किञ्चित् मध्ये वर्तते। यागात् प्रथमतः यागः अनुष्ठेयः, ततश्च अपूर्वं जायते। अपूर्वं तु बहुकालं तिष्ठति, कालान्तरे स्वर्गं जनयिष्यति इति मध्ये यद् अपूर्वमस्ति खलु तदेव कार्यम् इति प्राभाकरो वदति।
इदं तु अपूर्वं मानान्तरेण पूर्वं ज्ञातुमेव न शक्यते इति स्थितिः। तर्हि अपूर्वपरत्वं कार्यपरत्वं वेदान्तानां स्वीक्रियते चेत् अनुवादकत्वं वारयितुं शक्यते इति पूर्वपक्षिणा उक्तम्। इदम् अहं गत अवसरे उपपादयन् आसम्, तत्रैव मध्ये कश्चित् तान्त्रिकः क्लेशः जातः इति मध्ये स्थगनीयम् आपतितम्। अतः किञ्चित् पूर्वतनं रेकार्डिंग् श्रुत्वा इदं शृण्वन्ति चेत् अवगन्तुं शक्येत इति भावयामि। अपूर्वं कार्यम् इति पूर्वपक्षी वदति। तत्र सिद्धान्तिना कथं खण्डनं क्रियते इत्युक्ते गामानय इत्यत्र गवानयनं कार्यत्वेन प्रतीयते, कथं भवता उक्तम् अपूर्वं कार्यत्वेन प्रतीयते इति। तदानीं पूर्वपक्षी प्राभाकर मीमांसक अनुसारी कश्चित् स्वकीयाम् अभिसन्धिम् उद्घाटयति, स्वस्य अभिप्रायं स्पष्टीकरोति। सः किं वदति इत्युक्ते स्वर्गकामो यजेत इत्यत्र कश्चित् स्वर्गकामः नियोज्यः अधिकारी प्रतीयते। सः कार्यम् अवगच्छति, अस्माद् वाक्यात् किञ्चित् कार्यम् अवगच्छति इति वक्तव्यम्। यत् स्वर्गस्य साधनमेव न, तत्र इदं मम कार्यम् इति सः जानाति वा इत्युक्ते स्वर्गस्य साधनं यागः इति प्रतीयते, किन्तु यागः क्षणभङ्गुरः, क्षणद्वयं तिष्ठति सा क्रिया, यागरूपा क्रिया। तर्हि इदं मम कार्यम् इति सः किमर्थं जानीयात्? स्वर्गस्य यत् साधनमेव न भवति यागः, यागः स्वर्गस्य साधनं न भवति इति केन अभिप्रायेण उच्यते इत्युक्ते यागः क्षणिकः इति मनसि निधाय तथा उच्यते। स्वर्ग असाधने यागे इदं मम कार्यम् इति सः बुध्यते वा? न बुध्यते। स्वर्गसाधनत्वं यागे न भवितुम् अर्हति, यागस्य आशुतरविनाशित्वात्। तस्मात् किं यागजन्यं यद् अपूर्वम् अस्ति तत्र कार्यत्वं सः अवगच्छति, तदेव कार्यम् अवगच्छति यत् स्वर्गानुकूलं, यागस्तु स्वर्गानुकूलो नास्ति इति स्थितिः। एवं रूपेण अपूर्वस्य कार्यत्वम् अवगच्छति नियोज्यः। वैदिकवाक्यस्थले इदं चिन्तनं चलति इति ज्ञातव्यम्। लौकिकं वाक्यं यत् वर्तते गामानय घटं पश्य, तत्र सर्वत्रापि धात्वर्थः एव कार्यत्वेन प्रतीयते इति स्थितिः। किन्तु वेदे धात्वर्थस्य यागस्य कार्यत्वेन अवगमः कर्तुं न शक्यते, तत्र बाधकं किञ्चिदस्ति। अतः सः किं करोति? यागजन्यं यदपूर्वं तदेव स्वर्गसाधनत्वेन अवगच्छति, तत्रैव कार्यत्वम् अवगच्छति सः। एवं रूपेण वेदे स्थितिरस्ति इति स्वकीयं मतम् उद्घाटयति प्राभाकरमीमांसकः। तत्र सिद्धान्तिना उच्यते भवता यः मार्गः निरूपितः वर्तते तं मार्गम् अनुसृत्य भवता बौद्धवाक्यस्यापि सम्यक् प्रामाण्यम् उपपादयितुं शक्यते इति किञ्चिदिव उपहासं करोति। पश्यन्तु, स्वर्गकामः चैत्यं वन्देत इति किञ्चित् बुद्धप्रणीतं वाक्यमिति चिन्त्यताम्। चैत्यवन्दनम् इति तेषां काचित् क्रिया वर्तते, तैः प्रणीतं वाक्यं स्वर्गकामः चैत्यं वन्देत। किन्तु भवदुक्तप्रकारेण अत्र कार्यत्वम् अवगन्तुं शक्नुमः। कार्यपरं वाक्यमिदं। तर्हि कार्यपरत्वं वाक्यस्य वर्तते, अपूर्वपरत्वं वाक्यस्य वर्तते चेत् अत्रापि त्वया सम्यक् एव प्रामाण्यम् उपपादयितुं शक्येत इति सिद्धान्तिनां शङ्का। मया पूर्वमेव उक्तमासीत्, तत्र याः पङ्क्तयः पठ्यन्ते, का पंक्तिः सिद्धान्तपङ्क्तिः, का पंक्तिः पूर्वपक्षिणां पङ्क्तिः इति विवेकः कश्चिदपेक्षितः। इदानीम् अहं किञ्चित् स्मारणार्थम् उक्तवान् अस्मि। तत्र मया पङ्क्तयः पठ्यन्ते, पेज् नम्बर् 106 पेज् नम्बर् वर्तते। ह्यः गतपाठे इदम् उक्तमेव अस्ति, किञ्चित् स्मारणं, यतोहि मध्ये एव गतावसरे स्थगितमासीत् खलु, अतः किञ्चित् स्मारणार्थं बहु प्राक् पठामि। अत्र ब्रूमः किं पुनरिदं कार्यम् अभिमतमायुष्मतः यदशक्यं पुरुषेण ज्ञातुम् अपूर्वम् इति चेत् हन्त कुतस्त्यमस्य लिङ्गाद्यर्थत्वं तेन अलौकिकेन संगति संवेदन विरहात्। लोकानुसारतः क्रियायाः एव लौकिक्याः कार्यतया लिङ्गादेरवगमात्। स्वर्गकामो यजेत इति साध्यस्वर्गविशिष्टो नियोज्यः अवगम्यते। स च तदेव कार्यम् अवगच्छति यत् स्वर्गानुकूलम्।
न च क्रिया क्षणभङ्गुरा आमुष्मिकाय फलाय कल्पते आमुष्मिकाय स्वर्गाय कल्पते इति परिशेष्यात् वेदतः एव अपूर्वे कार्ये निनादीनां सम्बन्धग्रहः इति चेत् हन्त चैत्यवन्दनादिवाक्येष्वपि स्वर्गकामादिपदसम्बन्धात् अपूर्वकार्यत्वप्रसङ्गः इति एतावत्पर्यन्तं गते पाठे अस्माभिः चिन्तितम् इति स्मरन्तु। कः अन्ततो गत्वा किम् आगतमस्ति इत्युक्ते प्राभाकरमीमांसकेन या रीतिः अत्र प्रतिपादिता वर्तते तां रीतिम् अनुसृत्य बौद्धवाक्यस्य स्वर्गकामश्चैत्यं वन्देत इत्यादि वाक्यस्य अपि अपूर्वार्थत्वेन प्रामाण्यम् उपपादयितुं शक्यते इति स्थितिः। तत्र प्राभाकरः खण्डयति कश्चित् भेदः अस्ति। कः भेदः इत्युक्ते बौद्ध प्रणीतं यद्वाक्यं वर्तते स्वर्गकामः चैत्यं वन्देत इति यत् वाक्यं वर्तते तत्र पौरुषेयत्वं स्पष्टं वर्तते। पौरुषेयत्वं स्पष्टं वर्तते इत्युक्ते पौरुषेयत्वं प्रमितं वर्तते। स्वयं ते बौद्धाः वदन्ति अस्मदाचार्येण प्रणीतं रचितम् इदं वाक्यं। तर्हि तस्मिन् वाक्ये स्पष्टदृष्ट पौरुषेयत्वं तस्मिन् वाक्ये वर्तते। अतः तेन तद्वाक्यम् उदाहृत्य अत्र प्रश्नः न कर्तव्यः तस्य वाक्यस्यापि अपूर्वार्थत्वेन प्रामाण्यं स्यादिति न इति चेत् न तत्र पौरुषेयत्वं स्पष्टं वर्तते। अस्मदीये वाक्ये तु पौरुषेयत्वं नास्ति किल इति प्राभाकरः मध्ये वदति। किन्तु तस्य खण्डनं सिद्धान्तिना कथं क्रियते इत्युक्ते यथा तत्र पौरुषेयत्वम् अस्ति इति प्रमाणम् अस्ति तद्वदेव वेदस्य पौरुषेयत्वे तार्किकैः किञ्चित् प्रमाणं प्रदर्शितमेव किल। किं तत् प्रमाणम् इत्युक्ते अनुमानं प्रमाणम् उपन्यस्तम् अस्ति तार्किकैः। वेदः पौरुषेयः वाक्यत्वात् महाभारतवत् इति तदीयः अनुमानप्रयोगः अस्ति। तर्हि तत्र पौरुषेयत्वं यथा स्पष्टं तद्वदेव वेदे अपि पौरुषेयत्वम् एवं तार्किकेण अनुमीयते खलु। तत्र तव किम् उत्तरम् इति पृच्छामः। इति मध्ये एका पङ्क्तिः मीमांसकानाम् एका पङ्क्तिः सिद्धान्तिनां। मीमांसकानाम् इत्युक्ते प्राभाकरमीमांसकानाम् एका पङ्क्तिः सिद्धान्तिनां। पश्यन्तु पङ्क्तिं पठामि। का पङ्क्तिः कस्य आचार्यस्य मतमनुसृत्य प्रवर्तते इति सम्यक् ज्ञातव्यम्। एतावत्पर्यन्तं किं जातं हन्त चैत्यवन्दनादिवाक्येष्वपि स्वर्गकामादिपदसम्बन्धात् अपूर्वकार्यत्वप्रसङ्गः इति सिद्धान्तिनाम् उक्तम्। तथा च तेषाम् अपि अशक्यरचनात्वेन अपौरुषेयत्वापातः इति तावत्पर्यन्तं सिद्धान्तः जातः। इतः परं वैलक्षण्यं सूचयति। स्पष्टदृष्टेन पौरुषेयत्वेन वा तेषाम् अपूर्वार्थत्वप्रतिषेधे एतावत्पर्यन्तं प्राभाकरस्य मतम्। तत्र तु पौरुषेयत्वं स्पष्टं दृश्यते ज्ञायते अतः अपूर्वार्थत्वं तदीयवाक्यस्य नास्ति इति प्रतिषेधः कर्तुं शक्यते किल इति मीमांसकमतम्। एवं यदि क्रियते तर्हि इति अग्रे वेदान्तिनां वाक्यं वाक्यत्वादिना लिङ्गेन वेदानामपि पौरुषेयत्वम् अनुमितम् इति अपूर्वार्थता न स्यात्। भोः वेदेपि तार्किकेण अपौरुषेयत्वं नास्ति इति प्रतिपादितं किल। कः हेतुः वाक्यत्वं तत्र हेतुः उपन्यस्तः तार्किकैः। तथा च किं जातं तत्रापि पौरुषेयत्वमस्ति अत्रापि पौरुषेयत्वमस्ति। तस्य यथा अपूर्वार्थत्वं नास्ति प्रामाण्यं नास्ति तद्वदेव वेदस्यापि न स्यात् किल इति आक्षेपः। तदानीं प्राभाकरो वदति तार्किकाणाम् अनुमानं वयं प्रकारान्तरेण खण्डयामः। तार्किकाणां किम् अनुमानं वेदः पौरुषेयः वाक्यत्वात् भारतवत् इति अनुमानप्रयोगः अस्ति। अयं खण्डनीयः चेत् किं कर्तव्यं दोषः हेत्वाभासः कश्चिदत्र वर्तते इति प्रतिपादनीयम्। प्राभाकरः अथवा मीमांसकाः इमम् अनुमानप्रयोगं कथं खण्डयन्ति इत्युक्ते अत्र व्याप्यत्वासिद्धिः इति कश्चित् दोषः अस्ति इति तैरुच्यते। व्याप्यत्वासिद्धिः इत्युक्ते हेत्वाभासप्रकरणं पठितमस्ति चेत् सोपाधिको हेतुर्व्याप्यत्वासिद्धः इति तत्र आयाति।
अत्र प्रकृते कः उपाधिः इत्युक्ते स्मर्यमाणकर्तृकत्वम् उपाधिः। महाभारते स्मर्यमाणकर्तृकत्वं वर्तते, अतः महाभारतं पौरुषेयम्। वेदे स्मर्यमाणकर्तृकत्वं नास्ति, तस्मात् वेदस्य अपौरुषेयत्वम् इति एवं रूपेण मीमांसकाः तार्किकस्य अनुमानं खण्डयन्ति इति स्थितिः। तर्हि किं जातं पश्यन्तु, महाभारते स्मर्यमाणकर्तृकत्वं वर्तते, अतः तस्य पौरुषेयत्वम्। वेदे तु स्मर्यमाणकर्तृकत्वं नास्ति, वेदस्य कर्ता न स्मर्यते, तस्मात् वेदस्य स्मर्यमाणकर्तृकत्वं नास्ति, तस्मात् वेदस्य अपौरुषेयत्वम् इति तत्र खण्डनरीतिः वर्तते। तर्हि वयं पृच्छामः, इत्युक्ते मीमांसकेन तार्किकः इत्थं खण्ड्यते इत्युक्ते सोपाधिकत्वम् उद्भाव्य खण्डनं करोति इति स्थितिः। तर्हि वयं पृच्छामः, स्मर्यमाणकर्तृकत्वेन हेतुना पौरुषेयत्वं साध्यते, अस्मर्यमाणकर्तृकत्वेन हेतुना अपौरुषेयत्वं साध्यते इत्यस्यां स्थितौ तद् अपूर्वार्थत्वेन अपौरुषेयत्वम् इति त्वया कथम् उक्तम्? अपूर्वार्थत्वं तु अपौरुषेयत्वस्य वा पौरुषेयत्वस्य वा उपपादकम् एव न। तत्र पौरुषेयत्वं साधनीयं चेत् स्मर्यमाणकर्तृकत्वम् अपेक्षितम्, अपौरुषेयत्वं साधनीयं चेत् अस्मर्यमाणकर्तृकत्वम् अपेक्षितम्। अपूर्वार्थत्वम् अस्ति चेत् अपौरुषेयं भवति, सिद्धार्थत्वम् अस्ति चेत् पौरुषेयं भवति इति नास्त्येव नियमः। अपूर्वार्थत्वं तदुपपादकं न, अपौरुषेयत्व उपपादकं न। किं तर्हि अस्मर्यमाणकर्तृकत्वम् उपपादकम् इति स्थितिः। तदेव अत्र वदन्ति, पश्यन्तु। स्पष्टदृष्टेन पौरुषेयत्वेन वा तेषाम् अपूर्वार्थत्वप्रतिषेधे वाक्यत्वादिना लिङ्गेन वेदानामपि पौरुषेयत्वम् अनुमितम् इति अपूर्वार्थता न स्यात्। अन्यतस्तु वाक्यत्वादीनाम् अनुमानाभासत्वोपपादने अन्यस्मात् हेतोः वाक्यत्वादि लिङ्गक अनुमानस्य खण्डनं क्रियते चेत्, हेत्वाभासत्वं तत्र उपपाद्यते चेत्, कृतम् अपूर्वार्थत्वेन अत्र तदुपपादकेन, तर्हि अपूर्वार्थत्वम् आदाय वेदस्य अपौरुषेयत्वं साधयितुं न शक्यते। ततः सर्वापि सा रीतिः विफला भविष्यति, व्यर्था भविष्यति। अन्यतस्तु अन्यस्मात् कारणात् इति यावत्। किं तत्कारणं? स्मर्यमाणकर्तृकत्वम् उपाधिः इति उपाधिमुद्भाव्य त्वया खण्डनं क्रियते चेत् इति एतावान् अर्थः वर्तते। एतत् सर्वं ज्ञातव्यं चेत् दीपिकादिकम् अस्माभिः पठनीयं वर्तते। हेत्वाभासाः सम्यक् ज्ञातव्याः। अन्यतस्तु वाक्यत्वादीनाम् अनुमानाभासत्वोपपादने कृतम् अपूर्वार्थत्वेन अत्र तदुपपादकेन इति वाक्यार्थविचारः समाप्तः। यतोहि इतोपि अत्र चिन्तनं कर्तुं यद्यपि शक्यते, किन्तु भामतीकाराः वदन्ति मया एतत् अन्यस्मिन् ग्रन्थे उपपादितम् अस्ति इति वदन्ति। पश्यन्तु, उपपादितं च अपौरुषेयत्वम् अस्माभिः न्यायकणिकायाम् इह तु विस्तरभयान्नोक्तं। न्यायकणिका इति विधिविवेकस्य व्याख्यानं, विधिविवेकः इति मण्डनमिश्र प्रणीतो ग्रन्थः, तस्य व्याख्यानं न्यायकणिका वाचस्पतिमिश्रैः प्रणीता वर्तते। तस्मिन् ग्रन्थे अपौरुषेयत्वं विस्तरेण उपपादितम् अस्ति, अत्र तु दिङ्मात्रं प्रदर्शितम् इति जातम्। उपपादितं च अपौरुषेयत्वम् अस्माभिः न्यायकणिकायाम् इह तु विस्तरभयान्नोक्तम्। पश्यन्तु, तर्हि किं जातमिदानीं? स्मर्यमाणकर्तृकत्वम् अस्ति चेत् पौरुषेयत्वम्, अस्मर्यमाणकर्तृकत्वम् अस्ति चेत् अपौरुषेयत्वम्, अपूर्वार्थत्वम् अस्ति चेत् अपौरुषेयत्वम्, सिद्धार्थत्वम् अस्ति चेत् पौरुषेयत्वम् इति मतं खण्डितम्। तर्हि किं जातम्? वेदान्तवाक्यं सिद्धं ब्रह्म बोधयति चेदपि अपौरुषेयत्वहानिः कापि नास्ति। सिद्धपरत्वं भवतु वेदान्तानां, किन्तु मानान्तरेण ज्ञातुं न शक्यते इति एतत्तु उपपादितम् अस्माभिः। तत्र जीवब्रह्मैक्यं वेदान्तैकगम्यं यद्वर्तते तद् मानान्तरेण ज्ञातुं न शक्यते इति कृत्वा सिद्धार्थत्वेपि मानान्तरेण अगृहीतत्वात् वेदान्तः अनुवादकत्वेन अप्रमाणम् इति न वक्तुं शक्यते इति वाक्यार्थस्य निगमनं कुर्वन्ति अत्र भामतीकाराः। तेन पौरुषेयत्वे असिद्धे भूतार्थानामपि वेदान्तानां न सापेक्षतया प्रामाण्य विघातः।
वेदान्तानां भूतार्थत्वमस्ति चेत् सापेक्षत्वेन अप्रामाण्यं स्यात् इति पूर्वपक्षस्य खण्डनं कृत्वा इदं निगमनवाक्यम्। भूतार्थानामपि वेदान्तानां सापेक्षत्वेन प्रामाण्यविघातः इति नैव चिन्तनीयम्। तदेव उपपादयन्ति अग्रे। न च अनधिगतगन्त्रिता नास्ति येन प्रामाण्यं न स्यात्। अनधिगतं न विषयीकरोति खलु वेदान्तः। वेदान्तः प्रमाणम् इति वक्तव्यं चेत् वेदान्तेन प्रमा जननीया। का प्रमा? अनधिगतार्थविषयकज्ञानं प्रमा, अबाधितार्थविषयकज्ञानं प्रमा। इदानीं वेदान्तेन तु अनधिगतः कः अर्थः बोधितः अस्ति? सिद्धं वस्तु खलु बोधितं, तत्तु प्रमाणान्तरस्य विषयो भवति इति चेत् न। वेदान्तस्य यो विषयः सः प्रमाणान्तरेण न गृहीतः। अतः अनधिगतार्थविषयकत्वं नास्ति इति न, किन्तु अनधिगतार्थविषयकत्वम् अस्त्येव इति पङ्क्तेरर्थः। न च अनधिगतगन्त्रिता नास्ति येन प्रामाण्यं न स्यात्। कः तादृशः विषयः यः प्रमाणान्तरेण नैव गृहीतः, वेदान्तेन एव प्रथमतः बोध्यते इत्युक्ते जीवस्य ब्रह्मतायाः अन्यतो अनधिगमात्। जीवस्य ब्रह्मत्वं यदत्र उपपाद्यते, यद्वेदान्तैः प्रतिपिपादयुषितं तन्मानान्तरेण नैव अवगन्तुं शक्यते। अन्यतः अनधिगमात्, मानान्तरेण ग्रहीतुं न शक्यते। जीवस्य ब्रह्मत्वं वेदान्तैकगम्यम्। अतः अनधिगतार्थविषयकत्वं नास्ति इति न, अस्त्येव, तस्मात् प्रामाण्यमपि अस्ति। पश्यन्तु, न च अनधिगतगन्त्रिता नास्ति येन प्रामाण्यं न स्यात्। जीवस्य ब्रह्मतायाः अन्यतो अनधिगमात्। तदिदमुक्तं न च परिनिष्ठितवस्तुस्वरूपत्वेपि इति। पश्यन्तु, मूले किमस्ति? न च परिनिष्ठितवस्तुस्वरूपत्वेपि प्रत्यक्षादिविषयत्वं ब्रह्मणः तत्त्वमसि इति ब्रह्मात्मभावस्य शास्त्रमन्तरेण अनवगम्यमानत्वात् शास्त्रमेव शरणीकर्तव्यं। शास्त्रयोनित्वं ब्रह्मणः अखण्डितं, शास्त्रेणैव ब्रह्मात्मभावः अवगन्तुं शक्यते, मानान्तं तत्र नास्ति इति एकस्य प्रश्नस्य एतावत्पर्यन्तम् उत्तरम् आगतम्। पूर्वपक्षग्रन्थं स्मरन्ति चेत् तत्र आपादनप्रकारद्वयमासीत् पूर्वपक्षिणां। भूतं ब्रह्म बोधयति चेत् अनुवादकत्वेन अप्रामाण्यं, सापेक्षतया अनुवादकत्वं स्यात् इति एकः प्रश्नः। तस्य समाधानम् एतावत्पर्यन्तम् आगतम् अस्ति। अन्यः प्रश्नः कृतः आसीत्, प्रयोजनवदर्थं न बोधयन्ति वेदान्ताः, यत्तु हेयं वा स्यात् उपादेयं वा स्यात् तद्यदि बोध्यते वेदान्तेन तर्हि हातुः उपादातुश्च पुरुषार्थसिद्धिः स्यात्। वेदान्तैः बोध्यमानं ब्रह्म कीदृशं? हेयं वा उपादेयं वा इत्युक्ते उपेक्षणीयमिति त्वया उक्तं। हेयोपादेयत्वरहितं ब्रह्म वेदान्तेन बोध्यते, तर्हि अपुरुषार्थत्वं। नाम वेदान्तैः यत् वस्तु बोध्यते तद् हातुमपि न शक्यते, उपादेयमपि न भवति, तर्हि कथं वा पुरुषार्थः इति प्रश्नः आसीत्। तस्य उत्तरम् इतः परं वक्तव्यम् अस्ति। तदर्थं पातनिकां संगतिं वदन्ति भामतीकाराः। पश्यन्तु, द्वितीयं पूर्वपक्षबीजं स्मारयित्वा दूषयति। पूर्वपक्षग्रन्थः बहु प्राक् समाप्तः वर्तते, मध्ये महान् विचारः कृतः सिद्धान्तिना। अतः पूर्वपक्षस्य कदाचित् विस्मरणं भवेत् चेत् तदर्थं प्रश्नं स्मारयित्वा उत्तरं कथयिष्यन्ति भाष्यकाराः इति अत्र संगतिः लिखिता। द्वितीयं पूर्वपक्षबीजं। पूर्वपक्षबीजम् इत्युक्ते पूर्वपक्षः कः अस्ति? अत्र वेदान्तानां प्रामाण्यं नास्ति, प्रयोजनवदर्थबोधकत्वं नास्ति इति कृत्वा प्रामाण्यं नास्ति। तत्र बीजं किं? कारणं किं? हेयोपादेयत्वं नास्ति यस्मिन् ब्रह्मणि तादृशं ब्रह्म बोधयन्ति वेदान्ताः इत्येव खलु कारणं। तदेव वदन्ति, द्वितीयं पूर्वपक्षबीजं स्मारयित्वा दूषयति, यत्तु हेयोपादेयरहितत्वात् उपदेशानर्थक्यमिति नैष दोषः। उपदेशानर्थक्यमिति त्वया उच्यते, तत् कथं वा वयम् अङ्गीकर्तुं शक्नुमः? उपदेशानर्थक्यं नास्ति। किमर्थं नास्ति इति सम्यक् समीचीनः सरलः विचारः अस्ति। प्रकरणग्रन्थेषु अस्माभिः बहुवारं पठितः एव विचारः अस्ति। सरलया रीत्या अवगन्तुं शक्यते। पश्यन्तु, प्रागपि इदं पठितमस्ति।
विध्यर्थावगमात् खलु पारम्पर्येण पुरुषार्थ प्रतिलम्भः इह तु तत्त्वमसि इति अवगतिपर्यन्तात् वाक्यार्थज्ञानात् बाह्य अनुष्ठान आयास अनपेक्षात् साक्षादेव पुरुषार्थ प्रतिलम्भः नायं सर्पः रज्जुरियम् इति ज्ञानात् इव इति। सरलः विचारः। कर्मबोधकं किञ्चित् वाक्यमस्ति, क्रियापरं वचनं किञ्चित् वेदवचनं वैदिकश्रुतिः वर्तते चेत् अर्थज्ञानम् अस्माकम् उत्पन्नं तावता न सन्तोष्टव्यं। स्वर्गकामो यजेत इति वाक्यस्य अर्थः मया ज्ञायते चेत् कोऽपि पुरुषार्थो नास्ति। यागः स्वर्गसाधनं, यागेन स्वर्गं भावयेत् इति केवलं वाक्यार्थबोधः मम जातः वर्तते। किन्तु तदनन्तरं स्वर्गः पुरुषार्थः सुखं किञ्चित् प्राप्तव्यं चेत् तदर्थं मया यागस्य अनुष्ठानमपि कर्तव्यमस्ति। केवलं वाक्यार्थावगममात्रेण पुरुषार्थसिद्धिर्नास्ति। अत्र का स्थितिः इत्युक्ते तत्त्वमसि इति वाक्यं श्रुत्वा संस्कृतान्तःकरणः पुरुषः अवश्यं ब्रह्मसाक्षात्कारं प्राप्नोति। तदीया अविद्या निवर्तते, ब्रह्मस्वरूपस्य आविर्भावो भवति। तर्हि वाक्यार्थ अवगमादेव अत्र पुरुषार्थसिद्धिरस्ति। पुरुषार्थो नास्ति। अहेयम् अनुपादेयं च ब्रह्म बोधयति वेदान्तः। तस्मात् वेदान्तानां प्रयोजनवदर्थबोधकत्वं नास्ति। किञ्चिदपि प्रयोजनं न सिद्ध्यति इति न मन्तव्यम्। अस्माकं तु विशेषः वर्तते। कर्मकाण्डीय वेदभागः यः वर्तते तत्र कर्माणि कानिचित् विहितानि अस्माकं पङ्क्त्यर्थात् ज्ञायते चेदपि पराचीनं किञ्चित् अनुष्ठानं कर्तव्यं। तदानीमेव पुरुषार्थलाभः अस्ति। इह तु तथा न, किञ्चित् वैलक्षण्यमस्ति। किं वैलक्षण्यम् इत्युक्ते अवगतिपर्यन्तं ज्ञानं। साक्षात्कारः अविद्यानिवर्तकः उत्पन्नः चेत् साक्षादेव पुरुषार्थलाभः अस्ति। साक्षादेव ब्रह्मस्वरूपस्य आविर्भावो भवति। विलम्बोऽपि नास्ति इति स्थितिः। पश्यन्तु, इदं वैलक्षण्यं स्मरन्तु। विध्यर्थ अवगमात् खलु पारम्पर्येण पुरुषार्थ प्रतिलम्भः। विधिवाक्यं किञ्चिदस्ति, स्वर्गकामो यजेत इत्यादिकम्, अग्निहोत्रं जुहोति इति च। तस्य अर्थः मया ज्ञायते चेत् पुरुषार्थः अस्ति वा इत्युक्ते पारम्पर्येण पुरुषार्थस्य लाभो भवति। साक्षात् पुरुषार्थः कोऽपि नास्ति। वाक्यस्य अर्थः मया ज्ञायते चेत् कोऽपि पुरुषार्थो नास्ति। तदनन्तरं कर्म अनुष्ठेयं भवति, ततश्च अपूर्वं जायते, तद्बहुकालं तिष्ठति, कदाचित् तदपूर्वं स्वर्गाख्यं सुखं जनयिष्यति इति पारम्पर्येण पुरुषार्थ प्रतिलम्भः वर्तते। इह तु वेदान्ते तथा नास्ति, वैलक्षण्यम्। इह तु तत्त्वमसि इति अवगतिपर्यन्तात् वाक्यार्थज्ञानात् बाह्य अनुष्ठान आयास अनपेक्षा। बाह्यं किमपि अनुष्ठानं नापेक्षितं। कर्म ज्ञात्वा अनन्तरम् अनुष्ठेयं तत्, ततश्च पुरुषार्थलाभः। अत्र तु ब्रह्मसाक्षात्कारमात्रेण पुरुषार्थलाभः। बाह्य अनुष्ठानस्य आयासः कोऽपि नापेक्षितः। बाह्य अनुष्ठान आयास अनपेक्षात् साक्षादेव पुरुषार्थ प्रतिलम्भः। उदाहरणं, नायं सर्पः रज्जुरियम् इति ज्ञानादिव कस्यचित् रज्ज्वाम् अयं सर्पः इति भ्रमो जातः। तद्वशादस्य कम्पनादिकं जायते, भयम् अस्ति। इदानीम् अस्य साक्षात्कारो जातः। नायं सर्पः किन्तु रज्जुरियं। तदनन्तरम् अनेन किमपि अनुष्ठेयमस्ति वा? ज्ञानम् उत्पन्नं चेत् भयनिवृत्तिर्भवति इति स्थितिः। तदनन्तरं किमपि कर्तव्यं नास्ति। तद्वत् प्रकृतेऽपि अहं कर्ता, अहं भोक्ता, अहं गच्छामि, अहं स्थूलः, अहं ब्राह्मणः इति अध्यासाः सन्ति। अध्यासपरम्परा एव वर्तते। अतः दुःखम् अनुभूयते अस्माभिः। किन्तु अवगतिपर्यन्तं ब्रह्मज्ञानं, ब्रह्मसाक्षात्कारः विज्ञानिवर्तकः उत्पन्नश्चेत् तदनन्तरम् अयं भ्रमः नश्यति। असंसारिणम् आत्मानं यदा जानाति तदानीम् आत्मनि कर्तृत्वाध्यासः अपगच्छति इति स्थितिः। तदानीं तु पुरुषार्थप्रतिलम्बो भवति। साक्षात् किमपि अनुष्ठानं ततः परं न कर्तव्यमस्ति इति आशयः। अयं तु स्पष्टः विषयः। अयमेव प्रकर्षः कश्चित् वर्तते। पश्यन्तु, मूले किं लिखितं? नैष दोषः हेयोपादेयशून्य ब्रह्मात्मतावगमादेव सर्वक्लेश प्रहाणात् पुरुषार्थसिद्धिः। प्रकर्षेण हानं क्रियते। विध्यर्थज्ञानात् अस्य वेदान्तजन्यज्ञानस्य कश्चित् प्रकर्षः वर्तते। कः सः प्रकर्षः? विध्यर्थज्ञानानन्तरम् अनुष्ठानस्य अपेक्षा अस्ति। वेदान्तवाक्यजन्यज्ञानानन्तरं किमपि अनुष्ठेयं नास्ति। अयमेव प्रकर्षः अत्र विवक्षितः। तदेव वदन्ति सोऽयमस्य विध्यर्थज्ञानात् प्रकर्षः
एतदुक्तं भवति। अभिप्रायं सरलया भाषया प्रकटीकुर्वन्ति। अत्यन्तं प्रसिद्धः विचारः प्राप्तस्यैव प्राप्तिः परिहृतस्यैव परिहारः इत्यादि पदेन परिभाषादिग्रन्थेषु अस्माभिः इदं ज्ञातमेव वर्तते। केवलं मया पङ्क्तिः पठनीया वर्तते, तस्य अर्थः वर्णनीयः। विचारः महान् वाक्यार्थविचारः कोऽपि नास्ति अत्र। पश्यन्तु, एतदुक्तं भवति द्विविधं हि ईप्सितं पुरुषस्य। पुरुषः द्वयम् इच्छति। पुरुषस्य ईप्सितं द्विविधं वर्तते। किं? किञ्चित् अप्राप्तं ग्रामादि, किञ्चित् पुनः प्राप्तमपि भ्रमवशात् अप्राप्तम् इति अवगतं, यथा ग्रीवावनद्धं ग्रैवेयकम्। सरलः विचारः। ग्रामः मया न प्राप्तः वर्तते, किन्तु सः मया प्राप्तव्यः वर्तते। तर्हि अप्राप्तं किञ्चित् प्राप्तुम् इच्छति। पुरुषः द्विविधम् इच्छति इति उक्तं किल। ईप्सितं द्विविधम्। अप्राप्तं कदाचित् इच्छति, कदाचित् तु प्राप्तमेव इच्छति। ननु प्राप्तं कथम् इच्छति? प्राप्ते सिद्धे न इच्छा इति खलु न्यायः वर्तते। इत्युक्ते तत्र इदं स्मर्तव्यं, यद्यपि तत् प्राप्तं, किन्तु प्राप्तमिति न जानाति। मम तत्र भ्रमः अस्ति, मम इदम् अप्राप्तमिति। तत्र प्रसिद्धम् उदाहरणं सर्वैः ज्ञायते। कण्ठगतमाला, कण्ठे एव माला वर्तते, किन्तु कस्यचित् भ्रमो जातः, माला क्व गता? सः सर्वत्र अन्विषति, कुत्रापि न लभते, अतः दुःखम् अनुभवति। कश्चिदाप्तः आगत्य वदति, तव कण्ठे कण्ठाभरणम् इदं प्राप्तं मया इति व्यवहरति। किं प्राप्तमत्र? तत् पूर्वं प्राप्तमेव आसीत्। तस्य पुरुषस्य भ्रमः आसीत् न प्राप्तमिति। कुत्र गतं न जानामि, नष्टम् इति चिन्तयति, अतः दुःखम् अनुभवति। तदिदं ज्ञातव्यं। द्विविधम् ईप्सितम् इत्युक्ते किञ्चित् अप्राप्तम् इच्छति, किञ्चित् प्राप्तमपि इच्छति। प्राप्तं कथम् इच्छति इत्युक्ते प्राप्तमेव, किन्तु भ्रमवशात् अप्राप्तम् इति चिन्तयति। तर्हि प्राप्तमपि प्राप्तुम् इच्छति, अप्राप्तमपि प्राप्तुम् इच्छति इति स्थितिः। अत्र केवलं आलङ्कारिकाः शब्दाः प्रयुक्ताः, विषयस्तु अस्माभिः ज्ञायते एव इति स्थितिः। एतदुक्तं भवति द्विविधं हि ईप्सितं पुरुषस्य, इष्टं पुरुषस्य। किञ्चित् अप्राप्तं ग्रामादि, किञ्चित् पुनः प्राप्तमपि भ्रमवशात् अप्राप्तम् इति अवगतं, यथा स्वग्रीवावनद्धं ग्रैवेयकम्। ग्रैवेयकम् इत्युक्ते आभरणविशेषः। ग्रीवायां यः आभरणविशेषः ध्रियते सः ग्रैवेयकम् इति उच्यते। तर्हि ग्रैवेयकम् अत्रैव अस्ति, प्राप्तमेव वर्तते, किन्तु भ्रमवशात् अप्राप्तमिव। वस्तुतः अप्राप्तं वा न, अप्राप्तम् इव। प्राप्तम् एव अप्राप्तम् इव, अतः पुनः प्राप्तुम् इच्छति इति स्थितिः। इदं जातम् ईप्सितं द्विविधं, जिहासितम् अपि द्विविधं। परिहर्तुं योग्यं वस्तु अपि द्विविधं वर्तते। एवं जिहासितम् अपि द्विविधं। किञ्चित् अहीनं जिहासति, यथा वलयितचरणं फणिनं, किञ्चित् पुनः हीनमेव जिहासति, यथा चरणाभरणे नूपुरे फणिनम् आरोपितम्। पश्यतु, अहीनं जिहासति, हीनमेव जिहासति इति द्विविधं जिहासितम्। अहीनम् इत्युक्ते अत्यक्तं, तत् त्यक्तुम् इच्छति। द्वितीयं किं? त्यक्तमेव, किन्तु त्यक्तमिति न जानाति, अत्यक्तमिति भ्रमः अस्ति, तदपि जिहासति, त्यक्तुम् इच्छति इति स्थितिः। उदाहरणं किम् इत्युक्ते वलयितचरणं फणिनं जिहासति। चरणे द्वे, पादौ द्वौ वर्तेते, तत्र फणिना इत्युक्ते सर्पेण वेष्टनं कृतं, तदानीं वलयितम् इत्युक्ते वेष्टितम् इत्यर्थः। वलयितचरणं फणिनं सर्वोऽपि जिहासति। सम्यक्। इदं कस्य उदाहरणम्? अहीनं जिहासति। वस्तुतः वास्तविकः सर्पः वर्तते, पादं तत्र पादस्य वेष्टनं कृत्वा तिष्ठति। तादृशं सर्पं सर्वोऽपि मनुष्यः परित्यक्तुम् इच्छति इति स्थितिः। इदं वस्तुतः अहीनं जिहासति इत्यस्य उदाहरणं। द्वितीयम् उदाहरणमपि प्रसिद्धं, चरणाभरणं वर्तते, नूपुरं वर्तते। नूपुरे कस्यचित् अयं सर्पः इति भ्रमः जातः। तर्हि सः सर्पः अपि वारणीयः, सः सर्पः अपि जिहासितः, किन्तु वस्तुतः सः तत्र अस्ति वा? नास्ति। अत्यक्तं त्यक्तुम् इच्छति इति न, त्यक्तमेव, परिहृतमेव, किन्तु परिहर्तुम् इच्छति। परिहृतस्य परिहारः, त्यक्तस्य त्यागः, जिहासित किं हीनस्य हानम् इति अत्र व्यवहारः अस्ति। पश्यन्तु,
किंचित अहीनं जिहासति यथा वलयितचरणं फणिनं किंचित पुनः हीनमेव जिहासति यथा चरणाभरणे नूपुरे फणिनम् आरोपितम्। तत्र अप्राप्त प्राप्तौ च अत्यक्त त्यागे च बाह्य उपाय अनुष्ठान साध्यत्वात् तदुपाय तत्त्वज्ञानात् अस्ति पराचीन अनुष्ठानापेक्षा। अप्राप्तस्य प्राप्तिः अपेक्षिता चेत् किंचित् प्रयत्नेन मया प्राप्तिः संपादनीया वर्तते। अप्राप्तं किंचित् ग्रामादिकं वर्तते, तन्मया प्राप्तव्यं चेत् मया महान् प्रयासः कर्तव्यः वर्तते। यानेन वा पद्भ्यां वा कथञ्चित् महता प्रयासेन तत्र मया गन्तव्यं, किंचित् अनुष्ठानं कर्तव्यम्, अन्यथा अप्राप्तं प्राप्तुं न शक्यते ज्ञानमात्रेण। पश्यन्तु, तत्र मया ग्रामः प्राप्तव्यः, तत्र कः उपायः? यानेन वा गच्छतु पद्भ्यां वा गच्छतु इति आप्तेन उपदिष्टम्। इदानीम् उपायः मया ज्ञातः, उपायतत्त्वं ज्ञात्वा केवलं तूष्णीं भवामि, प्रयत्नमेव न करोमि, चेष्टादिकं मम नास्ति चेत् अप्राप्तं मया प्राप्तुं शक्यते वा? न। किन्तु तदर्थं ज्ञानादूर्ध्वं किंचित् अनुष्ठेयम् अस्ति, कर्तव्यम् अस्ति। कदा? अप्राप्तस्य प्राप्त्यर्थम्। एवमेव अहीनस्य हानार्थमपि प्रयत्नः कर्तव्यः। वस्तुतः मम चरणे तत्र सर्पः आवेष्टनं कृत्वा स्थितः चेत् तस्य वारणं कर्तव्यं चेत् मया प्रयत्नः कर्तव्यः खलु, पादस्य चेष्टादिकं कर्तव्यं खलु। केवलम् अयं सर्पः इति ज्ञात्वा किं भवति? किमपि कर्तव्यम् अस्ति। अप्राप्तस्य प्राप्त्यर्थं कः उपायः इति ज्ञात्वा पर्याप्तं न, उपायतत्त्वज्ञानादनन्तरं तत्र अनुष्ठानं किञ्चित् कर्तव्यम्। अनुष्ठानम् इत्युक्ते क्रिया काचित् प्रयत्नेन साध्या वर्तते इति स्थितिः। यदा तु प्राप्तमेव वर्तते किन्तु अप्राप्तमिति भ्रमो जातः, तत्र तु केवलं ज्ञानमात्रं पर्याप्तम्, अनन्तरं किञ्चित् अनुष्ठेयं नास्ति इति वदन्ति। पश्यन्तु, तत्र अप्राप्त प्राप्तौ च अत्यक्त त्यागे च बाह्य उपाय अनुष्ठान साध्यत्वात् तदुपाय तत्त्वज्ञानादस्ति पराचीन अनुष्ठानापेक्षा। न जातु ज्ञानमात्रं वस्तु अपनयति। इदानीं पश्यन्तु, तत्र वास्तविकः सर्पः वर्तते चेत् ज्ञानमात्रेण तस्य अपनयः कर्तुं शक्यते वा? न। किन्तु तत्र प्रयत्नस्य अपेक्षा अस्ति। न जातु ज्ञानमात्रं वस्तु अपनयति, न हि सहस्रमपि रज्जुप्रत्ययाः वस्तुसन्तं फणिनम् अन्यथैतुम् ईशते। तत्र वास्तविकः सर्पः वर्तते, किन्तु अहं तु तत्र ध्यानं करोमि, अयं न सर्पः किन्तु रज्जुरीयं रज्जुरीयं रज्जुरीयम् इति सहस्रवारं चिन्तयामि चेदपि वास्तविकः सर्पः ततः अपगच्छति वा? नैव अपगच्छति इति आशयः। न हि सहस्रमपि रज्जुप्रत्ययाः वस्तुसन्तं फणिनम् अन्यथैतुम् ईशते। समारोपिते तु प्रेप्सितजिहासिते। यदि तत्र प्रातिभासिकः सर्पः अस्ति इति चिन्त्यताम्, तर्हि सः ज्ञानमात्रेण गच्छति इति अग्रे उच्यते। समारोपिते तु प्रेप्सितजिहासिते तत्त्वसाक्षात्कारमात्रेण बाह्य अनुष्ठान अनपेक्षेण शक्येते प्राप्तुम् इव हातुम् इव। यः यत् ग्रैवेयकं ग्रीवायामेव वर्तते किन्तु मम भ्रमो जातः मया न प्राप्तमिति, तत्र तव कंठे कंठाभरणम् इति वाक्यं श्रुत्वा यः बोधः जायते तेन प्राप्तस्यैव प्राप्तिः वर्तते। तत्र किमपि अनुष्ठानं न कर्तव्यं, ज्ञानमात्रं पर्याप्तम्। यतोहि तद् आरोपितं वर्तते, अप्राप्तिः आरोपिता वर्तते इति। ग्रैवेयकम् अत्रैव वर्तते किन्तु तत्र नास्ति, ग्रैवेयक अभावः आरोपितः वर्तते, अप्राप्तिः आरोपिता वर्तते, सा तु तत्त्वज्ञानेन नश्यति इति स्थितिः। समारोपिते तु प्रेप्सितजिहासिते तत्त्वसाक्षात्कारमात्रेण बाह्य अनुष्ठान अनपेक्षेण शक्येते प्राप्तुमिव हातुमिव। तत्र कारणमुच्यते। समारोपमात्रजीविते हि ते केवलम् आरोपकाले एव तेषाम् अवस्थानं वर्तते इत्युक्ते ज्ञातैकसत्ताकत्वं वर्तते इति। यदा तत्र शुक्तौ रजतं दृश्यते तदानीमेव रजतं वर्तते। प्राक् अपि रजतं नासीत्, अनन्तरमपि रजतं न भवति, तत्काले केवलं प्रातिभासिकं रजतं किञ्चित् कालं तत्र वर्तते। एवमेव अप्राप्तिः भवतु अथवा आभरणस्य अभावो वा भवतु, यः प्रातिभासिकः वर्तते तस्य जीवनं कियत्पर्यन्तं, यावत्पर्यन्तम् आरोपः तावत्पर्यन्तं तस्य जीवनं, यावत्पर्यन्तं तद्विषयकज्ञानं तावत्पर्यन्तं तस्य प्रातिभासिकी सत्ता इति आशयः। समारोपमात्रजीविते हि ते समारोपितं च तत्त्वसाक्षात्कारः समूलघातम् उपहन्ति। तत्त्वसाक्षात्कारः किं करोति?
तस्य मूलं यद् अज्ञानं तस्यापि नाशं करोति, अज्ञानजन्यस्य आरोपितस्य अपि नाशं करोति इति स्थितिः। समारोपितं च तत्त्वसाक्षात्कारः समूलघातम् उपहन्ति। तथा इहापि दृष्टान्तः जातः। इहापि कथं तत्त्वज्ञानं पर्याप्तं तावता एव पुरुषार्थो लभ्यते इति वदन्ति। तथा इहापि अविद्यासमारोपितजीवभावे ब्रह्मणि, ब्रह्म कीदृशं वर्तते? अविद्यासमारोपितजीवभावं वर्तते। अविद्यया समारोपितः जीवभावः यस्मिन् ब्रह्मणि, तद्ब्रह्म अविद्यासमारोपितजीवभावं, जीवभावः इत्युक्ते जीवत्वम्, अविद्यया समारोपितं जीवत्वं यस्मिन् ब्रह्मणि तद्ब्रह्म अविद्यासमारोपितजीवभावः, जीवभावं तादृशे ब्रह्मणि आनन्दे वस्तुतः तत्र शोकदुःखादिकं वर्तते वा? न वर्तते। वस्तुतः शोकदुःखादिरहिते समारोपितनिबन्धनस्तद्भावः तत्त्वमसि इति वाक्यार्थतत्त्वज्ञानात् अवगतिपर्यन्तात् निवर्तते। यतः जीवत्वं संसारित्वं ब्रह्मणि आरोपितं वर्तते, तत्त्वमसि इति वाक्यार्थं ज्ञात्वा, इत्युक्ते यदा ब्रह्मसाक्षात्कारो भवति तदा आरोपस्य समूलघातस्य नाशो भवति इति स्थितिः। तर्हि किं भवति? निवर्तते। किं निवर्तते? जीवभावो निवर्तते। तथा इहापि अविद्यासमारोपितजीवभावे ब्रह्मणि आनन्दे वस्तुतः शोकदुःखादिरहिते समारोपितनिबन्धनस्तद्भावः जीवभावः, समारोपप्रयुक्तः तद्भावः जीवभावः, जीवत्वं संसारित्वं तत्त्वमसि इति वाक्यार्थतत्त्वज्ञानात् अवगतिपर्यन्तात् निवर्तते। जीवत्वं संसारित्वं च तत्त्वमसि इति वाक्यं श्रुत्वा यदा ब्रह्मसाक्षात्कारो जायते तदानीं निवर्तते इति स्थितिः। तन्निवृत्तौ प्राप्तमपि आनन्दरूपम् अप्राप्तमिव प्राप्तं भवति, त्यक्तमपि शोकदुःखादि अत्यक्तमिव त्यक्तं भवति इति स्थितिः। प्राप्तस्यैव प्राप्तिः। ब्रह्मानन्दः किं न प्राप्तः? प्राप्तः एव, किन्तु अप्राप्तत्वभ्रममात्रमासीत्। शोकदुःखादिकं किं न त्यक्तं वा? वस्तुतः वर्तते वा? वस्तुतो न वर्तते, किन्तु मम भ्रान्तिः इदं सर्वं वर्तते, अतः अत्यक्तमिव त्यक्तं भवति इति स्थितिः। पश्यन्तु, तन्निवृत्तौ प्राप्तमपि आनन्दरूपम् अप्राप्तमिव प्राप्तं भवति, त्यक्तम् अपि शोकदुःखादि अत्यक्तमिव त्यक्तं भवति, तदिदमुक्तं ब्रह्मात्मावगमादेव इति। कथं मूले किमस्ति? ब्रह्मात्मतावगमादेव सर्वक्लेशप्रहाणात् पुरुषार्थसिद्धेः इति मूले वर्तते। तस्यैव अर्थं वदन्ति। ब्रह्मात्मतावगमादेव जीवस्य सर्वक्लेशस्य इति। जीवस्य सर्वोऽपि क्लेशः कः? अध्यासः इति तस्य अर्थः। तत्र क्लेशपदस्य व्युत्पत्तिं वदन्ति। जीवस्य सर्वक्लेशस्य सवासनस्य विपर्यासस्य अविद्यासहितस्य अध्यासस्य इति आशयः। स हि क्लिश्नाति जन्तून् अतः क्लेशः। अध्यासः क्लेशः इति किमर्थम् उच्यते? सः जन्तून् क्लिश्नाति, दुःखाकरोति इति कृत्वा। स हि क्लिश्नाति जन्तून् अतः क्लेशः। तस्य प्रहाणात् इति उक्तं किल? तस्य अर्थः तस्य प्रकर्षेण हानात् पुरुषार्थस्य। कः पुरुषार्थः? दुःखनिवृत्तिः सुखावाप्तिश्च। तदेव उक्तं पुरुषार्थस्य दुःखनिवृत्ति सुखावाप्तिलक्षणस्य सिद्धेः इति जातम्। एतदुपरि तेन पृष्टमासीत् कुत्रचित् उपासना प्रकरणं वर्तते, तत्र देवता प्रतिपादनं वर्तते खलु, उपासनाविधिशेषत्वं ब्रह्मणः वर्तते खलु इत्येतत् सर्वं पृष्टं खलु। तस्य उत्तरं क्रमेण वदन्ति। यत्तु आत्मेत्येवोपासीत, आत्मानमेव लोकमुपासीत इति उपासनावाक्यगतदेवतादिप्रतिपादनेन उपासनापरत्वं वेदान्तानाम् उक्तं तद्दूषयति। अत्र इदं ज्ञातव्यम्, आत्मेत्येवोपासीत इति बृहदारण्यके यद्यपि वचनं वर्तते, किन्तु तत्र उपासना प्रकरणं न, तत् शुद्धज्ञानप्रकरणं वर्तते। अतः इदम् उदाहरणत्वेन वचनं नैव स्वीकर्तव्यमासीत् भामतीकारैः। द्वितीयं वचनं स्वीकुर्मः। आत्मानमेव लोकमुपासीत इत्यत्र उपासना प्रकरणं वर्तते। तर्हि उपासनावाक्यगतदेवतादिप्रतिपादनपरत्वं वर्तते खलु वेदान्तानां। तर्हि विधिशेषत्वम् आयाति, उपासना विधीयते, तच्छेषत्वेन ब्रह्म अपि बोध्यते इति स्थितिः।
इति प्रश्नः कृतः आसीत्। तद्दूषयति। किमस्ति मूले? देवतादिप्रतिपादनस्य तु स्ववाक्यगत उपासनार्थत्वेऽपि न कश्चित् विरोधः, न तु तथा ब्रह्मणः उपासनाविधिशेषत्वं सम्भवति एकत्वे हेयोपादेय शून्यतया क्रियाकारकादि द्वैत विज्ञानोपमर्दोपपत्तेः इति। पश्यन्तु, वेदान्तेषु बहुलम् उपासना विधायकानि वाक्यानि सन्ति। तेषु तेषु वाक्येषु देवता कश्चित् तत्र उपास्यः देवता विशेषः कश्चित् बोध्यते चेदपि समग्रस्यापि तत्प्रकरणस्य उपासनापरत्वम् इति तु नैव निर्णेतव्यम् इति स्थितिः वर्तते। तत्र कारणं वदन्ति भामतीकाराः। पश्यन्तु, देवतादिप्रतिपादनस्य तु आत्मेत्येतावन्मात्रस्य स्ववाक्यगत उपासनार्थत्वेऽपि न कश्चित् विरोधः, कोऽपि विरोधो नास्ति इति भाष्यकारेरुक्तं। तस्मिन् वाक्ये उपासना एव तात्पर्येण विधीयते, तच्छेषत्वेन देवतास्वरूपमपि बोध्यते चेत् कोऽपि दोषो नास्ति। तदुपरि प्रश्नः कर्तुं शक्यते, यदि न विरोधः सन्तु तर्हि वेदान्ताः देवताप्रतिपादनद्वारेण उपासनाविधिपराः इति प्रश्नः। यदि कस्मिंश्चित् वाक्ये उपासनं विधीयते तस्य वाक्यस्य उपासनायामेव तात्पर्यं, तत्र देवताप्रतिपादनं वर्तते, तत्सा च देवता उपासनायाः अंगं भवति इति यदि भवता अंगीक्रियते तर्हि समग्रस्यापि वेदान्तस्य उपासनाविधिशेष वेदान्तानाम् उपासनापरत्वं भवतु, ब्रह्मणश्च उपासनाविधिशेषत्वं भवतु इति प्रश्नः। तस्य उत्तरं न तु तथा ब्रह्मणः। भोः, उपासनं किञ्चित् वेदान्तेषु तात्पर्येण विधित्सितं वर्तते। सर्वोऽपि वेदान्तः उपासनार्थः उपासनाक्रिया एव तत्र प्राधान्येन बोध्यते इत्युक्ते कः क्लेशः इति वदन्ति। उपास्य उपासक उपासनादि भेदसिद्ध्यधीन उपासना इदमादौ ज्ञातव्यम्। काचित् उपासना इत्युक्ते किञ्चित् कर्म, काचित् क्रिया। तत्र उपास्यः देवताविशेषः अपेक्षितः अस्ति, उपासकः जीवः अपेक्षितः अस्ति, तदीयाया क्रिया उपासनं तदपि अपेक्षितमस्ति। इदं कीदृशं स्थलम् इत्युक्ते प्रमाणे प्रमाता, प्रमाणेन प्रमेयं जानाति। तर्हि किं किम् अपेक्षितं? प्रमाता अपेक्षितः, प्रमेयम् अपेक्षितं, प्रमाणम् अपेक्षितं, प्रमा अपेक्षिता। एतत् सर्वम् अपेक्षितं खलु। तद्वदेव काचित् उपासनक्रिया मया बोधनीया चेत् तत्र उपास्यः अपेक्षितः, उपासकः अपेक्षितः, उपासनम् अपेक्षितम्। एतत् सर्वं भिन्नं भिन्नं वर्तते चेत् किञ्चित् उपासनं तत्र निरूपयितुं शक्यते इति स्थितिः। प्रकृते तु किम् उक्तमस्ति इति पश्यामः। उपास्य उपासक उपासनादि भेदसिद्ध्यधीन उपासना। एतादृश भेदसिद्ध्यधीना भवति उपासना। न निरस्त समस्त भेद प्रपंचे वेदांत वेद्ये ब्रह्मणि संभवति इति न उपासना विधिशेषत्वं वेदान्तानां तद्विरोधित्वे न उपासना विधिशेषत्वं कॉमा वेदान्तानां तद्विरोधित्वात् इत्यर्थः। इत्युक्ते वेदांत वेद्यं ब्रह्म कीदृशं? निरस्त समस्त प्रपंचं वर्तते। समग्रोऽपि प्रपंचः तत्र आरोपितः वर्तते। तस्य आरोपितस्य प्रपंचस्य वास्तव पारमार्थिकी सत्ता नास्त्येव। तर्हि तत्र ब्रह्मणि ज्ञाते सति अयम् उपास्यः, अयम् उपासकः, अयम् उपासनां करोति इति सर्वोऽपि भेदप्रपञ्चः नास्त्येव खलु। तर्हि निरस्त समस्त भेदप्रपञ्चे वेदान्तवेद्ये ब्रह्मणि कथम् उपासनाविधिशेषत्वं सम्भवति? न उपासनाविधिशेषत्वं वेदान्तानां तद्विरोधित्वात् इत्यर्थः। इति एतावत्पर्यन्तं पूर्वपक्षबीजद्वयम् उपन्यस्य तत्र खण्डनरीतिः भामतीकारैः प्रदर्शिता वर्तते। किं जातम् इत्युक्ते वेदान्तैः भूतं ब्रह्म बोध्यते चेदपि मानान्तरस्य तत् विषयः न भवति इति कृत्वा अनुवादकत्वेन अप्रामाण्यं स्यात् इति नैव वक्तुं शक्यते इति एकः विचारः। द्वितीयः विचारः कः इत्युक्ते हेयोपादेयरहितं ब्रह्म बोध्यते, उपेक्षणीयं ब्रह्म बोध्यते, अतः अपुरुषार्थत्वं नाम पुरुषार्थः कोऽपि न जायेत इति अपि न चिन्तनीयम्। अत्र अवश्यं मोक्षाख्यः पुरुषार्थः ब्रह्मज्ञानेन भविष्यति इति एतत्। इत्युक्ते हेयम् अपि न उपादेयम् अपि न तादृशं ब्रह्म बोधयति चेत् प्रयोजनवदर्थबोधकत्वं न आगतं खलु इति प्रश्नः कृतः। तथा न प्रयोजनवानेव कश्चिदर्थः अत्र वेदान्तेषु प्रतिपाद्यते
इति जातम् उपासनाविधिशेषत्वं तु नास्ति। प्रामाण्यरक्षणाय तेन अयम् उपायः चिन्तितः आसीत्। क्रियापरत्वं वा भवतु, यदि तु तं पक्षं न रोचयन्ते तर्हि स्ववाक्यगत उपासनाविधिशेषत्वं च भवतु इति सर्वस्यापि पूर्वपक्षस्य उत्तरम् आगतमस्ति। एतदुपरि प्रासङ्गिकः कश्चित् विचारः अस्ति। इत्युक्ते क्रियाविधिशेषत्वं विनापि वेदान्तानां प्रामाण्यं वक्तुं शक्यते चेत् तर्हि पूर्वमीमांसकैः अर्थवादवाक्यानामपि तथैव प्रामाण्यम् उच्यताम्। किमर्थं तत्र एकवाक्यतां स्वीकृत्य क्रियापरत्वम् अर्थवादवाक्यानां स्वीकर्तव्यम् इति एतदुपरि प्रासङ्गिकः विचारः वर्तते। तं विचारं श्वः तं विचारं वयं पठामः इति स्थितिः। अनिर्वाच्या विद्या द्वितय सचिवस्य प्रभवतो विवर्तायस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्।